శ్రీ శివ అష్టోత్తర శతనామావళి. శివో మహేశ్వర శంభు పినాకీ శశిశేఖర వామదేవో విరూపాక్ష కపర్దీ నీలలోహిత శంకర శూలపాణిశ్చ ఖట్వాంగీ విష్ణువల్లభ శిపివేష్టోంబికానాథ శ్రీకంఠో భక్తవత్సల భవ సర్వస్త్రిలోకేశ శితికంఠ శివా ప్రియ ఉగ్ర కపాలే కామారి అంధకాసురసూదన గంగాధరో లలాటాక్ష కాళకాల కృపానిధి భీమ పరుషహస్తశ్చ మృగపాణిర్జటాధర కైలాసవాసీ కవచీ కఠోరస్త్రిపురాంతక వృషాంకో వృషభారూఢో భస్మోద్ధూలిత విగ్రహ సామప్రియ స్వరమయస్త్రయీమూర్తిరణీశ్వరः సర్వజ్ఞః పరమాత్మా చ సోమసూర్యాగ్నిలోచనः హవిర్యజ్ఞమయः సోమः పంచవక్త్రः సదాశివः విశ్వేశ్వరో వీరభద్రో గణనాథः ప్రజాపతిः హిరణ్యరేతా దుర్ధర్షో గిరీశో నగः భుజంగభూషణో భర్గో గిరిధన్వీ గిరిప్రియः కృత్తివాసా పురారార్తిర్భగవాన్ ప్రమథాధిపః మృత్యుంజయ సూక్ష్మతనుర్జగద్వ్యాపీ జగద్గురుః వ్యోమకేశో మహాసేన జనకాశ్చారు విక్రమః రుద్రో భూతపతిస్థాణురహిర్భృద్యో దిగంబరः అష్టమూర్తిరనేకాత్మా సాత్విక శుద్ధ విగ్రహः శాశ్వతః ఖండపరుషరజ పాశవిమోచకः మృడ పశుపతిర్దేవో మహాదేవో వ్యయో హరిః పూషదంతోభిద్రవ్యగ్నో దక్షాధ్వరహరోహరः భగనేత్రాభిదవ్యక్త సహస్రాక్షసహస్రపాత్ అపవర్గప్రదోనంతస్తారకః పరమేశ్వరः ఏవం శ్రీ శంభుదేవస్య నామ్నాం అష్టోత్తరం శతం సంపూర్ణం. ఓం శ్రీ ఆంజనేయ అష్టోత్తర శతనామస్తోత్రం. ఆంజనేయో మహావీరో హనుమాన్ మారుతాత్మజః తత్వజ్ఞానప్రదః సీతాదేవి ముద్రాప్రదాయకः అశోకవనికాచ్ఛేద సర్వమాయావిభంజనः సర్వబంధవిమోక్తా చ రక్షో విధ్వంసకారకः పరవిద్యాపరిహారः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत् सर्वदुःखहर सर्वलोकचारी मनोजवः पारिजातद्रुमलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्धलम्बमानाविशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः कबलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता
महिरावणमर्दनः स्फटिकाभो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननागहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमिप्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदंष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित् प्रहितामोघ ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी शरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेत् शृणुया नित्यं सर्वान् कामानवाप्नुयात् इति श्रीमद् आञ्जनेय अष्टोत्तरशतनामस्तोत्रम्। श्रीविनायक अष्टोत्तरशतनामस्तोत्रम्। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्वच्छिदीन्द्रश्रीप्रदो वाणीप्रदायकः सर्वसिद्धिप्रदः सर्वतनय शर्वरीप्रियः सर्वात्मकसृष्टिकर्ता देवानीकार्चितः शिवः सिद्धिबुद्धिप्रदः शान्तो ब्रह्मचारी गजाननः द्वैमातुरो मुनिस्तुत्यो भक्तिविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरशक्तिसंयुतः लम्बोदरशूर्पकर्णो हरिब्रह्मविदुत्तमः काव्यो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजापूरफलासक्तो वरदः शाश्वतकृती द्विजप्रियो वीतभयो गदीचक्रीक्षुचापधृत् श्रीदोज उत्पलकरः श्रीपतिस्तुतिहर्षितः काकुलाद्रिभेता जटिलश्चन्द्रचूडो मरेश्वरः नागयज्ञोपवीती च कलिकल्मषनाशनः स्थूलकण्ठः स्वयंकर्ता सामघोषप्रियः प्रियः परः स्थूलतुण्डो ग्रणीर्धीरो वागीशः सिद्धिदायकः दुर्वाबिल्वप्रियः कान्तः पापहारी समाहितः आश्रितः श्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तोच्युतार्च्य कैवल्यो सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदयितभयदो व्यक्तमूर्तिरमूर्तिमान् शैलेन्द्रतनुजोत्सङ्कखेलनोत्सुकामनसः स्वलावण्यसुधासारजितमन्मथविग्रहः समस्तजगदाधारो मायी मूषकवाहनः रमार्चितो विधिश्चैव श्रीकण्ठो विभूतेश्वरः चिन्तामणिद्वीपपतितः परमात्मा गजाननः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दुर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते इति भविष्योत्तरपुराणे
వినాయకాష్టోత్తరశతనామస్తోత్రం సంపూర్ణం. ఓం శ్రీరామరక్షాస్తోత్రం. ఓం శ్రీ గణేశాయ నమః. ఓం అస్య శ్రీరామరక్షాస్తోత్రమంత్రస్య బుధకౌశికఋషిः శ్రీ సీతారామచంద్రో దేవతా అనుష్ఠుప్ఛందः సీతాశక్తిः శ్రీమాన్ హనుమాన్ కీలకం. శ్రీరామచంద్ర ప్రీత్యర్థే శ్రీరామరక్షాస్తోత్రజపే వినియోగः. ధ్యానం ధ్యాయేదాజానుబాహుం ధృతశరధనుషం బద్ధపద్మాసనస్థం పీతం వాసోవసానం నవకమలదళస్పర్ధినేత్రం ప్రసన్నం వామాంకారూఢ సీతాముఖకమలమిలల్లోచనం నీరదాభం నానాలంకారదీప్తం దదతమురుజటామండలం రామచంద్రం. స్తోత్రం. చరితం రఘునాథస్య శతకోటిప్రవిస్తరం ఏకైకమక్షరం పుంసాం మహాపాతకనాశనం ధ్యాత్వా నీలోత్పలశ్యామం రామం రాజీవలోచనం జానకీ లక్ష్మణోపేతం జటాముకుటమండితం శాసితూనధనుర్బాణ పాణిం నక్తం చరాంతకం స్వలీలయా జగత్రాతుం ఆవిర్భూతం అజం విభుం రామరక్షాం పఠేత్ ప్రాజ్ఞః పాపఘ్నం సర్వకామదాం శిరో మే రాఘవః పాతు ఫాలం దశరథాత్మజः కౌసల్యేయౌ దృశౌ పాతు విశ్వామిత్రः ప్రియకృతి ఘ్రాణం పాతు మఖత్రాత ముఖం సౌమిత్రివత్సలः జిహ్వాం విద్యానిధిః పాతు కంఠం భరతవందితः స్కంధౌ దివ్యాయుధః పాతు భుజౌ భగ్నేశకార్ముకः करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यं पातु खरध्वंसि नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटिं पातु शक्तिनी हनुमत्प्रभुः उरु रघुत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः पादौ विभीषण श्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुसुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगज्जत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारये तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताग्नः सर्वत्र लभते जयमङ्गलम् अधिष्ठवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां
मां रक्षः कुलनिहान्तारौ त्रायेतां नो रघुत्तमौ अत्तः सद्य धनुषा विशश्रुषा वाक्षयाशुग निषङ्गसङ्गिनौ रक्षणाय मम राम लक्ष्मणावग्रतः पति सदैव गच्छताम् सन्नद्धः कवची खड्गे चापबाणधरो युवा गच्छन् मनोरधानश्च रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्ण कौसल्येयो रघुत्तमः नाना राक्षसवीरशूरनिधने धीरं महानायकं कौसल्यातनयं पवित्रचरितं वन्देऽम्बुदश्यामलं दैत्यानां नाशनार्थं करधृतधनुषं शिष्टरक्षार्धपाणिं योगीनां मानसन्दें मुखकमलदया वीक्षणं भक्तबन्धुं वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभ श्रीमान प्रमेय पराक्रमः इत्येतानि जपे नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं पद्माक्षं पीतवासनं स्तुवन्ति नामभिर्धिर्नैर्नते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तौ वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानाम् अर्जनं
तर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमु रामाय तस्मै नमः रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने इति श्रीबुधकौशिकमुनिविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्। श्रीगुरुस्तोत्रम् अखण्डमण्डलाकारौ व्याप्तयेन चराचरं तत्पदं दर्शितयेन तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुषुर्मीलितयेन तस्मै श्रीगुरवे नमः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं तत्पदं दर्शितयेन तस्मै श्रीगुरवे नमः चिन्मयो व्यापि यत्सर्वं त्रैलोक्यं सचराचरं तत्पदं दर्शितयेन तस्मै श्रीगुरवे नमः सर्वश्रुतिशिरोरत्नविराजितपदाम्बुजः वेदान्ताम्बुजः सूयो यः तस्मै श्रीगुरवे नमः चैतन्यशाश्वतः शान्तः व्योमातीतो निरञ्जनः बिन्दुनादकलातीतः तस्मै श्रीगुरवे नमः ज्ञानशक्तिसमारूढः तत्त्वमाला विभूषितः भुक्तिमुक्तिप्रदाता च तस्मै श्रीगुरवे नमः अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने आत्मज्ञानप्रदानेन तस्मै श्रीगुरवे नमः शोषणं भवसिन्धोश्च ज्ञापनं सारसम्पदः गुरोः पादोदकं सम्यक् तस्मै श्रीगुरवे नमः न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः मन्नाथ श्रीजगन्नाथ मद्गुरु श्रीजगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः गुरुरादिरनादिश्च गुरुः परमदैवतं गुरोः परतरं नास्ति तस्मै श्रीगुरवे नमः ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यौ विमलमचलं सर्वाधि साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तन्नमामि त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव त्वमेव सर्वं मम देवदेव त्वमेव सर्वं मम देवदेव।
श्रीमहालक्ष्मी स्तुतिः। आदिलक्ष्मी नमस्तेस्तु परब्रह्मस्वरूपिणी। यशो देहि धनं देहि सर्वकामांश्च देहि मे। संतानलक्ष्मी नमस्तेस्तु पुत्रपौत्रप्रदायिनी। पुत्रान् देहि धनं देहि सर्वकामांश्च देहि मे। विद्यालक्ष्मी नमस्तेस्तु ब्रह्मविद्यास्वरूपिणी। विद्यां देहि कलां देहि सर्वकामांश्च देहि मे। धनलक्ष्मी नमस्तेस्तु सर्वदारिद्र्यनाशिनी। धनं देहि श्रियं देहि सर्वकामांश्च देहि मे। धान्यलक्ष्मी नमस्तेस्तु सर्वाभरणभूषिते। धान्यं देहि श्रियं देहि सर्वकामांश्च देहि मे। मेधालक्ष्मी नमस्तेस्तु कलिकल्मषनाशिनी। प्रज्ञां देहि श्रियां देहि सर्वकामांश्च देहि मे। गजलक्ष्मी नमस्तेस्तु सर्वदेवस्वरूपिणी। अश्वांश्च गोकुलं देहि सर्वकामांश्च देहि मे। वीरलक्ष्मी नमस्तेस्तु सर्वकार्यजयप्रदे। वीर्यं देहि बलं देहि सर्वकामांश्च देहि मे। जयलक्ष्मी नमस्तेस्तु पराशक्तिस्वरूपिणी। जयं देहि शुभं देहि सर्वकामांश्च देहि मे। भाग्यलक्ष्मी नमस्तेस्तु सौमाङ्गल्यविवर्धिनी। भाग्यं देहि श्रियं देहि सर्वकामांश्च देहि मे। कीर्तिलक्ष्मी नमस्तेस्तु विष्णुवक्षस्थलस्थिते। कीर्तिं देहि श्रियं देहि सर्वकामांश्च देहि मे। आरोग्यलक्ष्मी नमस्तेस्तु सर्वरोगनिवारिणी। आयुर्देहि श्रियं देहि सर्वकामांश्च देहि मे। सिद्धलक्ष्मी नमस्तेस्तु सर्वसिद्धिप्रदायिनी। सिद्धिं देहि श्रियं देहि सर्वकामांश्च देहि मे। सौन्दर्यलक्ष्मी नमस्तेस्तु सर्वालङ्कारशोभिते। रूपं देहि श्रियं देहि सर्वकामांश्च देहि मे। साम्राज्यलक्ष्मी नमस्तेस्तु भुक्तिमुक्तिप्रदायिनी। मोक्षं देहि श्रियं देहि सर्वकामांश्च देहि मे। मङ्गले मङ्गलाधारे माङ्गल्ये मङ्गलप्रदे। मङ्गलार्थं मङ्गलेशि माङ्गल्यं देहि मे सदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। शुभं भवतु कल्याणि आयुरारोग्यसम्पदां। मम शत्रुव्याधिविनाशाय दीपज्योतिर्नमोऽस्तुते। मम शत्रुव्याधिविनाशाय दीपज्योतिर्नमोऽस्तुते। मम शत्रुव्याधिविनाशाय दीपज्योतिर्नमोऽस्तुते। नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेश शिरोवतु प्राणे स प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु। देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकार्येषु मङ्गां वाजानिरीश्वरः। पालयेन्मां सदा कर्मसाफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितु सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भम्। आदित्यहृदयं ध्यानं ध्येयः सदा सवित्रमण्डलमध्यवर्ती। नारायणसरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी। हारी हिरण्मयवपुद्धृतशङ्खचक्रः। स्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं।
दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषि राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावना एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदः कामो यमो सोमाह्यपाम्पतिः पितरो वसवः साध्या हस्विनौ मरुतौ मनुः वायुर्वह्निप्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिदस्वसहस्रार्चि सप्तसप्तर्मरीचिमान् तिमिरोन्मथनः शम्भुः स्पष्ट्वा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरः स्तवनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खशिशिर्नाशनः व्योमनाथस्थमो भेदी ऋग्यजुत्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानच्युतेशाय सूर्यादित्यवर्जसे भास्वते सर्वभाक्षाय रौद्राय वपुषे नमः तमोज्ञाय हिमज्ञाय शत्रुज्ञायामितात्मने कृतज्ञज्ञाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमोस्तमोभिनिज्ञाय रुचये लोकसाक्षिणे नाशयत्येष वै भूतं तथैव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापत्सु कृच्छ्रेषु कान्तरेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिं एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तथागस्त्यो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्वा तु हरं
परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन् सर्वयत्नेन महता वधे तस्य ध्रुवो भवत् अथ रविरवदर्निरीक्ष रामं मुदितमनाः परमं प्रहृष्यमाण निशिचरपतिसंक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति।